संगथे ओम हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातधने धनं मे जुहतां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधन धान्यं हस्त्यश्वाजा विगोरथं प्रजानां भवसि माता मीड्यो अध्वरेषु सनाच्च होता नव्यश्च तत्सीनो बृहस्पतिर्दधातु ओम शान्ति नमो वाचस्पत मानसानि प्राणापानो मृत्योर्मापातं प्राणापानो मामाहादिष्टं मयि मेधां मयि प्रजां मयि यज्ञस्तेजो दधातु मयि मेधां मयि प्रजां मयीन्द्र इन्द्रियं दधातु मयि समिध्यते श्रद्धया विन्दते हविः श्रद्धां भगस्य मूर्धनि वचसा वेदयामसि प्रियग्श्रद्धेवं भोजेषु यज्वसु अस्माकमुदितं गृधि श्रद्धां देवं मेधासुरभिर्विश्वरूपा हिरण्यवर्णा जगदीशकन्या ऊर्जस्पति पयसा पिन्वमाना सामां मेधा वर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोऽथ बिल्वः तस्य फलानिदपदानदन्तु माजान्तराजाश्च बाह्या अलक्ष्मीः उपेतुमान् देव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासाबलान् ज्येष्ठामलक्ष्मीर्णाशजाम्यहुम् अभूतिमसमृद्धिं च सर्वान् निर्णद मे गृहात् गन्धद्वारान् दुराधरे वर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोऽथ बिल्वः तस्य फलानिदपदानदन्तु माजान्तराजाश्च बाह्या अलक्ष्मीः उपेतुमान् देव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासाबलान् ज्येष्ठामलक्ष्मीर्णाशजाम्यहुम् अभूतिमसमृद्धिं च सर्वान् निर्णद मे गृहात्